ओं श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः वरवरद सर्वजनमे वशमानय स्वाहा ओं ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिण्यै नमः ओं नमः शिवाय ओं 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 श्रीगुरुभ्यो नमः मुगलिचर्लवेणुगोपालदत्तात्रेय नमः ओं ऐं द्रौं ब्रूं श्रीं वेणुदत्तलक्ष्मीदेव्यै नमः ओं शां मं जां ऐं ओं शां दों त्रं ओं नमः शिवाय वेणुदत्तात्रेय नमः ओं ऐं द्रौं ब्रूं श्रीं वेणुदत्तलक्ष्मीदेव्यै नमः ओं कमलाल श्रीमेरुचक्रमा नमः ओं श्रीमात्रे नमः ओं नमः शिवाय ओं श्रीमात्रे नमः ओं श्रीबाला त्रिपुरसुन्दरी देव्यै नमः श्रीबाला पञ्चचामरस्तवः गिरीन्द्रराजबालिकां दिनेशतुल्यरूपिकां प्रवालजाप्यमालिकां भजामि दैत्यमर्दिकां निशेषमौलिधारिकां नुमुण्डपङ्क्तिपङ्लोभिकां नवीनयौवनाख्यकां स्मरामि पापनाशिकाम् भवान्नवातु तारिकां भवेन सार्धकेलिकां कुतर्ककर्मभङ्गिकां नमामि प्रौढरूपिकां स्वरूपरूपकालिकां स्वयं स्वयं भूसात्विकां स्वात्मिकां खगेशराजदण्डिकां मयेकरां सुबीजकाम् नचानभूमिशायिकां विशालभीतिवारिणीं तुषारतुल्यवाचिकां सनिम्नतुङ्गनाभिकां सुपट्टवस्त्रसाजिकां सुकिङ्किणी विराजितां सुबुद्धिबुद्धिदायकदायिकां सुरासदा सुपीयकां सक्लीं ससौ ससर्गकां सनातनेशचाम्बिकां सक्लीं ससौ ससर्गकां सनातनेशचाम्बिकां ससृष्टिपालनाशिकां प्रणौमि दीर्घकेशकां सहस्रमार्गपालिका परात्मभव्यकां सुचारुचारुवक्त्रका शिवं ददातु भद्रिका इच्चेतत्परमं गुह्यां पञ्चचामरसंज्ञकं बालाग्रेयः पठति च तस्य सिद्धिर्भवेत् ध्रुवं यं यं चिन्तयते कामं तं तं प्राप्नोति साधकः सिद्धिः करतले तस्य मृते मोक्षमवाप्नुयात् इति श्रीबाला पञ्चचामरस्तवः सम्पूर्णम्। श्रीबाला भुजङ्गस्तोत्रं मध्यकरिष्ये नमः। श्रीनीललोहित उवाच जगद्योनिरूपां सुवेशिं च रक्तां गुणातीतसंज्ञां महागुह्यगुह्यां महासर्पभूषां भवेशादिपूज्यां महात्युग्रबालां भजेऽहं हि नित्याम् महास्वर्णवर्णां शिवपृष्ठसंस्थां महामुण्डमालां गले शोभमानां महाचर्मवस्त्रां महाशङ्खहस्तां महात्युग्रबालां भजेऽहं हि नित्याम् सदा सुप्रसन्नां धृता सूक्ष्मसूक्ष्मां वराभीतिहस्तां धृतावाक्षपुस्ताम् महाकिन्नरेशीं भगाकारविद्यां महात्युग्रबालां भजेऽहं हि नित्यां तिनीं तिकिनीनां रवां किङ्किणीनां महालापशब्दं तथैधै महानृत्य महात्युग्रबालां भजेऽहं हि नित्यां ननानारिरे महायेश शम्भो बसो रक्तपानां धीमीं धीं मृदङ्गस्य शब्दं महात्युग्रबालां भजेऽहं हि नित्यां महाचक्रसंस्थां
श्रीमाता स्वरूपं शिवार्धङ्गभूतां महापुष्पमालां महादुःखहर्त्रीं महाप्रेतसंस्थां महाच्युग्रबालां भजेऽहं हि नित्याम् पुरत्पद्मवक्त्रां इमां सोःकलापां महाकोमलाङ्गीं सुरेशेन मान्यां जगत्पालनैकाग्रचित्तां सुपुष्टां महात्युग्रबालां भजेऽहं हि नित्यां महादैत्यनाशिं सुरानित्यपालीं महाबुद्धिराशिं कवीनां मुखस्तां जटीनां हृदिस्थां मनूनां शिरस्तां महात्युग्रबालां भजेऽहं हि नित्याम् भुजङ्गाख्यं महास्तोत्रं त्रिषु लोकेषु दुर्लभं महासिद्धिप्रदं दिव्यं चतुर्वर्गफलप्रदं सर्वक्रतुफलं भद्रे सर्वव्रतफलं तथा सर्वदानोद्भवं पुण्यं लभते नात्र संशयः विवादे कलहे घोरे महादुःखे पराजये ग्रहदोषे महारोगे पठेत् स्तोत्रं विचक्षणः सर्वदोषा विनश्यन्ति लभते वाञ्छितं फलं द्वितीयागे पठेत् देवी सर्वशत्रुक्षयो भवेत् महाचक्रे पठेत् देवी लभते परमं पदं पूजान्ते पठते भक्त्या महाबलिफलप्रदं पितृगेहे तुल्यपथे सूर्यागारे शिवालये बिल्वमूले चैकवृक्षे रतौ मधुसमागमे पठे स्तोत्रं महेशानि एवन्मुक्तः स उच्यते त्रिकालं पठते नित्यं देवी पुत्रत्वमाप्नुयात् इति श्रीकालानलतन्त्रे श्रीबालाभुजङ्गस्तोत्रं सम्पूर्णम्। ॐ श्रीबालादेव्यै नमः। ॐ श्रीबालादेव्यै नमः। ॐ श्रीबालादेव्यै नमः। श्रीबालामन्त्रगर्भाष्टकम् अद्य करिष्ये नमः। ऐङ्काररूपिणीं सत्याम् ऐङ्काराक्षरमालिनीम् ऐं बीजरूपिणीं देवीं बालादेवीं नमाम्यहं। वाग्भवां वारुणी पीतां वाचा सिद्धिप्रदां शिवां बलिप्रियां वरालाढ्यां वन्दे बालां शुभप्रदां लाक्षारसनिभां त्रक्ष्यां ललज्जिह्वां भवप्रियां लम्बकेशीं लोकधात्रीं बालां द्रव्यप्रदां भजे। यैकारस्तां यज्ञरूपां यूं रूपां मन्त्ररूपिणीं युधिष्ठिरां महाबालां नमामि परमार्थदां। नमस्तेस्तु महाबालां नमस्ते शङ्करप्रियां नमस्तेस्तु गुणातीतां नमस्तेस्तु नमो नमः। महामणिं मन्त्ररूपां मोक्षदां मुक्तकेशिनीं मांसासी चन्द्रमौलिं च स्मरामि सततं शिवां स्वयंभुवां स्वधर्मस्थां स्वात्मबोधप्रकाशिकां सर्वास्वर्णाभरणदीप्ताङ्गं बालां ज्ञानप्रदां भजे। हा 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 शब्दनिरतां हास्यां हास्यप्रियां विभुं हुङ्कारैर्दैत्यकण्ठाख्यां श्रीबालां प्रणमाम्यहम्। इत्यष्टकं महापुण्यं बालाया सिद्धिदायकं ये पठन्ति सदा भक्त्या गच्छन्ति परमां गतिम्। इति कुलचूडामणितन्त्रे श्रीबालामन्त्रगर्भाष्टकं सम्पूर्णम्। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। ओम शांति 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 स्वस्ति।